ओम ह्रींकारासनगर्भिता नलसितां सौक्लीं कलां बिभ्रति सौवर्णां वरदायिने वरसुधा धन्तां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां सद्भूषितामुज्ज्वलां तां गौरीं त्रिपुरां परां परकलां श्रीचक्रसञ्चारिणीम् अस्य श्री शुद्धशक्तिमाला महामन्त्रस्य उपस्थेन्द्रियाधिष्ठायि वरुणादित्य ऋषिः दैवी गायत्री छन्दः सात्विकाकार भट्टारिका पीठस्थितकामेश्वराङ्गनिलय महाकामेश्वरी श्रीललितापरा भट्टारिका देवता ऐं बीजं क्लीं शक्तिः सौकीलकं मम खड्गसिद्ध्यर्थे सर्वाभीष्टसिद्ध्यर्थे दिव्ये विनियोगः ध्यानम् तादृशं खड्गमाप्नोति येन हस्ते स्थितेन वै अष्टादश महाद्वीप सम्राट् भोक्त भविष्यति आरक्तावां त्रिनेत्रवर्णिमवसनां रत्नदाडङ्करम्याम् हस्ताम्बोजैः सभाशाङ्कुशमदन धनुस्साजकैर्विस्फुरन्ति आपीनोत्तङ्गवक्षोरः कलशलटताराहारोज्ज्वलाङ्गी ध्यायेदं गौरहस्तां वर्णिमवसनाम् ईश्वरीमीश्वराणां नमित्यादि पञ्चपूजां कुर्यात् गं पृथिवीतत्त्वात्मने गन्धं परिकल्पयामि हम आकाशतत्त्वात्मने पुष्पं परिकल्पयामि यं वायुस्तत्त्वात्मने धूपं